श्रीरामपट्टाभिषेकः शिरस्यञ्जलिमादाय कैकेय्यानन्दवर्धनः बभाषे वरदा ज्येष्ठं रामं सत्यपराक्रमं पूजिता मामिका माता दत्तं राजमिदं मम दत्तददावि पुनस्तुभ्यं यथा त्वमददा मम दुरमेघाकिनान्यस्तां ऋषिभेन बलीयसा किशोरीव गुरुं वारं नवोढुमहमुत्सह वारिवेगेन महता पिन्नस्येदूरिव क्षरन् दुर्बन्धन्नमिदं मन्ये राजचित्रमसंवृतम् गतिं करैवा स्वस्य हंसस्येव वचावायस नान्वेदुमुत्सहे राम मार्गम् अरिन्दम यथाचारो वितो वृक्षो जातश्चान्तर्निवेशने महांश्च सुदुरारोहो महास्कन्द प्रशाकवान् श्रियेदपुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थं यस्य हेतोस रोप्यते येषोपमा महाबाहो त्वदर्थं वेत्तुमर्हसि यस्मान्मनुजेन्द्रत्वं भक्तान् कृत्यान् नशादिः जगदत्याभिषिक्तं त्वाम् अनुपश्यतु सर्वतः प्रतबन्धमिवादित्यं मध्याह्ने दीप्ततेजसं दूर्यशृङ्गादनिर्घोषैः काञ्जीनूपुरनिस्मनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघवः।